श्री एकश्लोकी भागवतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम् एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनम्। मायापूतनजीवितापहरणं गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसच्छेदनकौरवादिहननं कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्। आदौ देवकी देवी गर्भजननं। गोपीगृहे वर्धनं। मायापूतनजीवितापहरणं। गोवर्धनोद्धारणं। कंसच्छेदनकौरवादिहननं। कुन्तीसुतां पालनम्। एतद्भागवतं पुराणकथितं श्रीकृष्णलीलामृतम्।